चतुष्कृता धर्म संस्थापनार्थाय संभवामि युगे युगे जयन्मतर्पयति नित्यं एवं यो वेत्ति तत्त्वतः त्वत्पादेहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतरागभयक्रोधा मन्मया मामुपाश्रिता बहवो ज्ञानतपसा पूता मद्भावमागता ये यदा मां प्रपद्यन्ते तां सदैव भजाम्यहम् मम वर्त्म्यानुवर्तन्ते मनुष्या पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त ये देवता क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्